नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओं नमः पाणिनि कात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यः नमो ऋषिभ्यो मुनिभ्यो गुरुभ्यः। पूर्वमस्माभिः अपादानम् अधीतं पञ्चम्याः विधाने कर्मप्रवचनीयसंज्ञा केषामस्ति केषु अर्थेषु कर्मप्रवचनीयसंज्ञायां सत्यां तेषां प्रयोगे का विभक्तिर्भवति इति अधीतम्। अप आङ् परि एतेषां त्रयाणां कर्मप्रवचनीयसंज्ञा केषुचिदर्थेषु उक्ता। अपापर्याणयोः वर्जने अर्थे आङ् इत्यस्य मर्यादायाम् अभिविधौ च कर्मप्रवचनीयसंज्ञा भवति इति। तदा एतेषां प्रयोगे वस्तुतः द्वितीया प्राप्ता तां बाधित्वा पञ्चमी भवति। एतेषु अर्थेषु विद्यमानाः यदि तर्हि कर्मप्रवचनीयसंज्ञायां सत्यां पञ्चमी। यदि अन्येषु अर्थेषु विद्यमानाः तर्हि कर्मप्रवचनीयसंज्ञा अस्ति चेदपि अनेन पञ्चमी न भवति, तत्र द्वितीया भवति इति परिविषयेपि उक्तं। वर्जनार्थकः परिः अस्ति चेदेव पञ्चमी भवति। वर्जनात् भिन्नेषु अर्थेषु लक्षणादिषु अर्थेषु विद्यमानः यदि परिः तद्योगे तु कर्मप्रवचनीययुक्ते द्वितीया इति द्वितीया विभक्तिरेव भवति इति अधीतम्। अनन्तरम् अन्यदेकम् एव अवशिष्टं प्रायः कर्मप्रवचनीयसंज्ञाविधायकं तद्योगे पञ्चमी विधानं च अत्र तत् सूत्रं वदति प्रतिः प्रतिनिधिप्रतिदानयोः। प्रतिः प्रतिनिधिप्रतिदानयोः प्रति इत्यस्य कर्मप्रवचनीयसंज्ञा भवति कदा प्रतिनिधि अर्थे प्रतिदाने च अर्थे एतयोः अर्थयोः प्रतिः उक्तसंज्ञः स्यात्। एतयोः अर्थयोः नाम प्रतिनिधि अर्थे प्रतिदाने च अर्थे विद्यमानः यः प्रतिः सः उक्तसंज्ञः अर्थात् कर्मप्रवचनीयस्य प्रसङ्गः इति हेतोः कर्मप्रवचनीयसंज्ञः स्यात्। प्रति इत्यस्यापि अन्येषु अर्थेषु कर्मप्रवचनीयसंज्ञा उक्ता। केषु अर्थेषु? लक्षण इत्थं भूताख्यानं केवलं तत्रैव खलु उक्तं। लक्षण इत्थं भूताख्यान भागवीप्सा एतेषु अर्थेषु प्रति इत्यस्य कर्मप्रवचनीयसंज्ञा अस्ति, अतः कर्मप्रवचनीययुक्ते द्वितीया भवति इति अधीतम्। अनन्तरं केवलस्य प्रति इत्यस्य प्रयोगे अपि द्वितीया भवति इति वार्तिकमेकम् अधीतं खलु। उभसर्वतसोः कार्या धिगुपर्यादिषु त्रिषु ततोऽन्यत्रापि दृश्यते इति उक्तं। तत्र अन्यत्र इत्यस्य प्रपञ्चत्वेन अन्यदेकं वचनं वदति खलु। किं समयानिकषाः प्रतियोगेऽपि तत्र आरम्भः कश्चन अस्ति। समयानिकषाः परितः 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 सर्वतः उभसर्वतसोः అది అయిపోయింది. ఇది పరితః అభితః సమయానికష ఇది సూత్ర వార్తికం. అక్కడ సర్వతః అయిపోతుంది, ఇక్కడ పరితః అభితః వస్తాయి. పరితః అభితః సమయానికషాः प्रतियोगेऽपि ఇది వార్తికం. తత్ర प्रतियोगे द्वितीया भवति इति वदति, परन्तु अर्थः कः इति तु तत्र न उक्तः। प्रतीत्यस्य कर्मप्रवचनीयसंज्ञा भवति, कर्मप्रवचनीययुक्ते द्वितीया भवति इति सः प्रसङ्गः अपि वर्तते लक्षण इत्थं भूताख्यान भागवीप्सा इति अर्थेषु। अन्यत् प्रतियोगे द्वितीया भवति इति वदति केन? तेन वार्तिकेन। अधुना प्रति इत्यस्य यदि प्रतिदानार्थः प्रतिनिध्यर्थः वर्तते तर्हि तस्य कर्मप्रवचनीयसंज्ञायां सत्यां पञ्चमी विभक्तिर्भवति इति वदति। केन? प्रतिनिधिप्रतिदाने च यस्मात् इति सूत्रेण। प्रतिनिधि प्रतिदाने च यस्मात् प्रतिनिधिर्वर्तते तस्मात् पञ्चमी भवति इति प्रतियोगे पञ्चमी भवति। अत्र कर्मप्रवचनीयैः योगे पञ्चमी स्यात्। प्रद्युम्नः कृष्णात् प्रति तिलेभ्यः प्रतियच्छति माशान् इति उदाहरणद्वयम्। प्रद्युम्नः कृष्णात् प्रति अत्र प्रद्युम्नः प्रतिनिधिर्वर्तते कृष्णस्य,
युद्धे वा अन्यस्मिन् कस्मिंश्चित् कार्यक्रमे प्रद्युम्नः कृष्णस्य प्रतिनिधिः इति। अत्र प्रति इति प्रतिनिध्यर्थे कर्मप्रवचनीयसंज्ञकः, तद्योगे पञ्चमी च कृता, तेन कृष्ण यस्मात् प्रतिनिधिरस्ति तस्मात् पञ्चमी। अतः कस्य प्रतिनिधिः वर्तते? प्रद्युम्नः, कृष्णस्य, तस्मात् कृष्णशब्दात् पञ्चमी। तिलेभ्यः प्रतियच्छति माशान्, अत्र प्रतिदानं वस्तुविनिमयः इति प्रसिद्धः अस्ति खलु। एकं स्वीकृत्य अन्यत् किञ्चित् देयम्, अधुनापि अस्ति तथा एक्स्चेञ्ज् आफर्स्। तथा तिलेभ्यः प्रतियच्छति माशान्, तिलेभ्यः माशान् प्रतियच्छति, तिलानां प्रतिदानत्वेन माशान् यच्छति इति। एतयोः उभयोः अपि व्याख्यां पश्यामः। प्रतिः प्रतिनिधि, सदृशः प्रतिनिधिः, दत्तस्य प्रतिनिर्यातनं प्रतिदानं। प्रतिनिधिर्नाम कः? सदृशः, समानः। प्रतिदानं नाम किं? दत्तस्य प्रतिनिर्यातनं, किञ्चित् दत्तं तस्य स्थाने अन्यत् किमपि प्रत्यर्पयति इति प्रतिनिधि प्रतिदानम् इति उच्यते। उक्तसंज्ञः नाम कर्मप्रवचनीयसंज्ञकः इत्यर्थः। प्रतिनिधि अत्र सूत्रोक्तविषये इत्यर्थः। सूत्रे यस्मादिति षष्ट्यर्थे पञ्चमी अत्र इति व्याख्यायाम्, अत्र कर्मप्रवचनीयैः योगे। सूत्रे यस्मादिति षष्ट्यर्थे पञ्चमी अस्मादेव निर्देशात्। कृष्णस्य प्रतिनिधिः इति तु ज्ञापकसिद्धं न सर्वत्र इति समाधेयम्। अयं कश्चन अन्यः विषयः। कः? प्रतिनिधि इति शब्देन योगे पञ्चमी भवति इति वक्तुं किञ्चित् सूत्रं नास्ति। प्रतिनिधि इति शब्देन योगे, न तु प्रतिनिधौ प्रतियोगे कर्म पञ्चमी विभक्तिरिति। एषः कः विषयः? प्रतिनिधिः इति शब्दः यदि प्रयुक्तः तर्हि पञ्चमी भवति इति अनेनैव सूत्रेण ज्ञायते। यस्मात् प्रतिनिधिः इति उक्तं खलु, तेन यस्य प्रतिनिधिः इति षष्ट्यर्थे पञ्चमी सिद्ध्यति इति ज्ञायते। एतत् स्पष्टम्, अवगतं सर्वैः? आम् आम्। सर्वे अवगतवन्तः खलु? अन्येपि? आम्। अतः अत्र प्रतिनिधि इति शब्देन योगे षष्ट्यर्थे पञ्चमी कथम् एवं ज्ञायते? अनेनैव निर्देशेन। कः सः निर्देशः? प्रतिनिधि प्रतिदाने च यस्मात् इति पञ्चम्यन्तनिर्देशः। सर्वदा प्रतिनिधिशब्देन योगे पञ्चमी एव भवति वा षष्ट्यर्थे इति चेत् न, क्वचित् षष्ठी अपि अस्ति। कथं? कृष्णस्य प्रतिनिधिः, अधुना कः वयङ्को वा? कृष्णस्य प्रतिनिधिः इति षष्ट्यन्तप्रयोगः अपि दृश्यते। कथं तत्र षष्ठी इति चेत् एकं परिभाषारूपम् अत्र प्रतिपादयति। किं? ज्ञापकसिद्धं न सर्वत्र इति इयम् एका परिभाषा अस्ति। ज्ञापकसिद्धं न सर्वत्र, समासान्तकार्यम् अनित्यम् इति काश्चन परिभाषाः परिभाषेन्दुशेखरे अन्ते विद्यमानाः सन्ति। ज्ञापकसिद्धं न सर्वत्र, ज्ञापकसिद्धं नाम येन केनापि यत् किञ्चित् नूतनं बोधितं तत् सर्वत्र प्रवर्तते इति नास्ति। अधुना पञ्चमी भवति इति साक्षात् पाणिनिः सूत्रेण नोक्तवान्। पाणिनेः सूत्ररचनया इदं ज्ञातं प्रतिनिधिशब्दप्रयोगे पञ्चमी भवति इति। अतः पाणिनिः अस्मान् ज्ञापयति स्वकीयेन आचरणेन। तेन ज्ञापिताः वयम् एतत् सर्वदा प्रवर्तते इति न जानीमः, परन्तु प्रयोगाः तथा दृश्यन्ते इति कृत्वा एवं परिभाषा काचिदागता, ज्ञापकसिद्धं न सर्वत्र इति। अतः यत्किञ्चित् ज्ञापितः कश्चन विषयः यः कोऽपि, सः सर्वत्र प्रवर्तेत इति नास्ति नियमः। क्वचित् प्रवर्तते, क्वचित् न प्रवर्तते। अप्रवृत्तिं स्थलं दृष्ट्वा कथं तत्र ज्ञापितः विषयः न प्रवृत्तः इति न चिन्तनीयं।
किमर्थं ज्ञापकसिद्धं न सर्वत्र इति एतया परिभाषया अनेकेषु स्थलेषु अप्रवृत्तिः उक्ता एव। स्पष्टं खलु एतावत्? आम्। अनन्तरं सूत्रस्य अर्थं विवृणोति। तथा च यत्सम्बन्धिनी प्रतिनिधि प्रतिदाने यत्सम्बन्धप्रतिनिधिः यत्सम्बन्धप्रतिदानं वर्तते तस्मात् कर्मप्रवचनीययुक्तात् पञ्चमी तस्मात् पञ्चमी विभक्तिर्भवति कदा कर्म प्रति इति कर्मप्रवचनीययुक्ते इति एतावत् सिद्धम्। प्रद्युम्नः कृष्णात् प्रति इति युद्धादौ प्रद्युम्नः कृष्णनिरूपितसादृश्यवान् इत्यर्थः। प्रद्युम्नः कृष्णात् प्रति इति उदाहरणमस्ति। अत्र प्रति इति प्रतिनिधि अर्थे विद्यमानः, अतः तस्य प्रतिः प्रतिनिधिप्रतिदानयोः इति कर्मप्रवचनीयसंज्ञा प्रति इत्यस्य तेन कर्मप्रवचनीययुक्ते द्वितीयायां प्राप्तायाम् अनेन सूत्रेण पञ्चमी विधीयते। प्रतिनिधिप्रतिदाने च यस्मादिति पञ्चमी विधीयते। अतः प्रद्युम्नः कृष्णात् प्रति कस्य प्रतिनिधिः वर्तते? प्रद्युम्नः कृष्णस्य। अतः कृष्ण इति शब्दात् पञ्चमी विभक्तिः कृता। पञ्चम्यर्थः सादृश्यं प्रतिस्तु तद्योतकः। एतादृशं कर्मप्रवचनीययुक्ते द्वितीया इत्यत्रापि अधीतम्। द्वितीयायाः अर्थः लक्षणम् अप इति तु तस्य द्योतकः, परि इति तु तस्य द्योतकः इत्यधीतं। तथा अत्रापि वदति। अत्र प्रतिनिधिः सादृश्यं पञ्चम्याः अर्थः प्रति इति तस्य द्योतकः अस्ति। कस्य? सादृश्यस्य द्योतकः इति। एवं तिलेभ्यः प्रतियच्छति माशान् ऋणत्वेन गृहीतान् तिलान् स्वरूपेण मूल्याद्यात्मना वा प्रत्यर्पयति इति कर्मणि पञ्चमी अकर्तर्युणि। ऋणत्वेन गृहीतान् तिलान् स्वरूपेण मूल्याद्यात्मना वा प्रत्यर्पयति। अत्र किं वदति? तिलान् स्वीकृतवान्, तस्य स्थाने माशान् अर्पयति। एवं खलु? स्पष्टं वा इदम्? अतः अत्रापि प्रति इत्यस्य कर्मप्रवचनीयसंज्ञायां पञ्चमी विभक्तौ तिलेभ्यः प्रतियच्छति माशान्। यस्य प्रतिदानत्वेन अन्यत् किञ्चित् ददाति, अन्यत् किञ्चित् प्रतिनिधिः, यस्य प्रतिनिधिः यस्य च प्रतिदानं तस्मात् पञ्चमी। अतः तिल इत्यस्मात् पञ्चमी। स्पष्टं खलु? अनन्तरं कर्मणि पञ्चमी। कर्मणि पञ्चमी नाम तिलान् गृहीतवान् खलु, तत्र कर्म वर्तते इति कृत्वा पञ्चमी इति एषः व्याख्याता वदति। तथा कर्मणि पञ्चमी इति वा तथा पूर्वम् एतादृशमेव किञ्चित् अस्माभिः चर्चितं। किं कर्तरि षष्ठी विभक्तिविषये चतुर्थ्याः प्रसङ्गे कर्तरि चतुर्थी भवति। यस्मिन् कस्मिंश्चित् प्रसङ्गे षष्ठ्याः अपवादः, षष्ठी प्राप्ता चेत् सम्प्रदानसंज्ञा विधीयते, कर्तृसंज्ञायां प्राप्तायां सम्प्रदानसंज्ञा विधीयते अथवा अपादानसंज्ञा विधीयते इत्यादिकं किञ्चित् अधीतं। तत्र वस्तुतः विषयः एवं भवति, अर्थात् शेषत्वविवक्षायां षष्ठी प्राप्तायां भाषायाम् अन्या काचित् विभक्तिर्दृश्यते, अतः सम्प्रदानसंज्ञा अपादानसंज्ञा इत्युक्त्वा तत्र ताः विभक्तयः अन्यानि यानि कानिचन संज्ञान् निमित्तीकृत्य प्रवर्तमानानि कार्याणि तानि निर्वोढुम् एषः तथा सम्प्रदानसंज्ञा अपादानसंज्ञा इति वदति। स्पष्टं वा? अतः अत्रापि कर्मणि पञ्चमी नाम वस्तुतः कर्मसंज्ञा एतां क्रियां निरूप्य नास्ति। प्रतियच्छति इत्यत्र माशानामेव प्रतिदानं वर्तते।
तिलानां तु ग्रहणे कर्मत्वम् अस्ति स्पष्टम् आम् भवती स्मरति वा पूर्वं कश्चन एतादृशः एव प्रसङ्गः भवत्या एव पृष्टः इति कुत्र इति न स्मरामि क्वचित् कर्तृसंज्ञा इति उक्ता अथवा सम्प्रदानत्वं न प्राप्नोति चेत् अथवा कर्तृसंज्ञा अस्ति इति वदति चेत् तस्य प्रयोगः कथं स्यात् इति भवत्याः प्रश्नः आसीत् सम्प्रदानसंज्ञायाम् इत्येव स्मरामि अनन्तरं प्रविश अत्र यत्सम्बन्धिनी प्रतिनिधिप्रतिदाने इति अस्ति खलु एवं प्रतिनिधिप्रतिदाने इत्यत्र द्वितीया खलु तत्र स्त्रीलिङ्गे द्वितीया न नपुंसकम् यत्सम्बन्धिनी तदपि नकारान्तः खलु अस्तु नपुंसके भवति अनन्तरम् अकर्तर्युणे पञ्चमी अनेन साक्षात् पञ्चमी विधीयते कुत्र हेतौ विधीयते कर्तृवर्जितं यदृणं हेतुभूतं ततः पञ्चमी स्यात् कर्तृवर्जितं यदृणं ऋणं यदस्ति कर्तृवर्जितं नाम कर्तारं त्यक्त्वा कर्तारं विहाय यद् अन्यदस्ति हेतुभूतं ऋणं ततः पञ्चमी यदि ऋणमेव कर्ता भवति तर्हि तत्र पञ्चमी न भवति स्पष्टं हेतुः यः वर्तते ऋणं यदस्ति तत् कर्ता यदि नास्ति कस्याञ्चित् क्रियायां यदि ऋणं कर्तृत्वेन नास्ति तर्हि हेतुभूतस्य तस्य ऋणस्य अथवा हेतुभूतात् तस्मात् ऋणवाचकात् पञ्चमी विभक्तिर्भवति उदाहरणार्थं शताद् बद्धः बन्धनक्रियायां शतस्य हेतुत्वम् अस्ति अतः शता इत्यस्मात् अनेन ऋणवाचकत्वमेव एतद् शतं गृहीतवान् ऋणत्वेन अतः बद्धः तस्मात् शत इति शब्दात् पञ्चमी विभक्तिर्भवति शताद् बद्धः अकर्तरि इति किं शतेन बन्धितः अत्र कथम् अकर्तरि कर्तृवाचकः यदि अस्ति ऋणभूतः हेतुभूतं तद् कर्तृत्वेन यदि निर्दिष्टं तर्हि तत्र पञ्चमी न भवति उदाहरणार्थं शतेन बन्धितः अत्र अर्थः कः शतेन बन्धितः नाम शतं कस्माचित् गृह्णाति ऋणत्वेन सः न प्रत्यर्पयति तदा तेन कुपितः सन् यः ऋणदाता किं करोति तं बद्ध्वा आनेतुं निर्दिशति तदा शतं किं करोति नाम शतमेव अत्र प्रेरयति अन्यं कमपि एतस्य बन्धने अतः शतस्य अत्र ऋणदातुः प्रेरणत्वेन विवक्षितत्वात् तस्य कर्तृत्वं वर्तते अतः शतेन बन्धितः इति निजन्तात् क्तप्रत्ययः शतेन बद्धः अथवा शतात् बद्धः इत्यत्र केवलात् बन्धधातोः क्तप्रत्यये बद्धः इति निष्पन्नम् अनुनासिकस्य लोपे अत्र बन्धितः इति बन्धधातोः प्रेरणार्थे निचि तस्मात् क्तप्रत्ययः बन्धितः अतः अत्र प्रेरयति शतं बन्धनक्रियायाम् अन्यं कमपि अतः कर्तृत्वेन विद्यमानत्वाद् ऋणस्य अत्र पञ्चमी न अपि तु तृतीया स्पष्टमिदम् अत्र व्याख्यां पश्यन्तु अकर्तर्युणे
हेतौ इति सूत्रम् अनुवर्तते अस्मिन् सूत्रे अकर्तरि हेतुभूते ऋणे विद्यमानात् अकर्तरि हेतुभूते ऋणे हेतुभूतं यद् ऋणं ऋणं यद् हेतुभूतं कर्तृसंज्ञावर्जितम् अथवा कर्तृभिन्नं तस्माद् ऋणवाचकात् पञ्चमी भवति कर्तृवर्जितम् इति कर्तृसंज्ञारहितम् इत्यर्थः शताब्बद्धः इति नियमितकाले प्रत्यर्पणाभावे सति सुवर्णादिशतेन ऋणेन हेतुना अधमर्णः बद्धः इति अस्य वाक्यस्य अर्थः ऋणदाता ऋणग्रहीतारं बध्नाति तत्र हेतुः कः ऋणग्रहीतुः बन्धने शतं किमर्थं प्रत्यर्पयामि मासे इति उक्त्वा गृह्णाति परन्तु मासेन प्रत्यर्पयति मासम् अतीतमिति कृत्वा ऋणदाता तं बध्नाति अतः सुवर्णादिशतेन ऋणेन हेतुना अधमर्णः बद्धः अधमर्णस्य बन्धनक्रियायां हेतुः कः सुवर्णादिशत प्रत्यर्पणाभावः हेतुः हेतुतृतीयायां प्राप्तायाम् अत्र पञ्चमी विधीयते इति शतेन बन्धितः इति अधमर्णः उत्तमर्णेन इति शेषः बन्धेः हेतुमन्यन्तात् कर्मणिक्तः बन्धेः बन्धधातोः हेतुमन्यन्तान् नाम निच् प्रत्ययः सत्यापभाष इति स्वार्थे अपि एकः वर्तते सत्यापभाषरूपवीणातूलश्लोकसेना इति अत्र हेतुमति च इति सूत्रेण निच् हेतुमान् नाम कः अर्थः अत्र हेतु इति शब्देन कः स्वीक्रियते हेतुमत् नाम हेतुः नाम तत्प्रयोजको हेतुश्च इति हेतुसंज्ञा एवं तत्प्रयोजको हेतुश्च प्रयोजकः यः अस्ति प्रयोज्यस्य प्रेरकः यः सः तद्वती हेतुमत् नाम प्रयोजककर्तृमान् इति प्रयोजककर्ता यस्मिन् अस्ति तत् तस्मात् हेतुमति च इति सूत्रेण निच् अतः तस्मात् पुनः कर्मणि प्रत्ययः अधमर्णः उत्तमर्णेन बद्धः इति अन्यन्तस्य अर्थः अधमर्णः उत्तमर्णेन बद्धः अधमर्णः नाम यः ऋणग्रहीता उत्तमर्णः नाम ऋणदाता तेन उत्तमर्णेन अयम् अधमर्णः बद्धः शतेन ऋणेन प्रयोजककर्त्रा उत्तमर्णेन प्रयोज्यकर्त्रा बन्धनं कारितः अधमर्णः इति ण्यन्तस्य अर्थः उत्तमर्णेन अधमर्णः बद्धः इति बन्धधातोः निजरहिते प्रयोगः तस्य अर्थः एवं भवति उत्तमर्णः अत्र कर्ता अस्ति सः अधमर्णं बध्नाति इति साक्षात् कर्तरिप्रयोगः तस्य कर्मणिक्तान्तेन प्रयोगे कर्तुः अनुक्तत्वाद् उत्तमर्ण इति कर्तृसंज्ञकात् तृतीया विभक्तौ उत्तमर्णेन अधमर्णः बद्धः इति केवलं ण्यन्तरहितं वाक्यम् इदं तस्य च अयम् अर्थः सम्पन्नः तस्य यदा प्रयोजकः कश्चन प्रेरयिता अस्ति कस्य उत्तमर्णस्य कः वर्तते शतमिति ऋणम् अत्र प्रेरकमस्ति कस्य उत्तमर्णस्य प्रेरकम् अतः प्रयोजककर्ता कः वर्तते अत्र शतं प्रयोजयति उत्तमर्णं तस्मात् प्रयोजकत्वात् अस्य हेतुत्वं तु अस्ति परन्तु कर्तृत्वमपि अस्ति तस्मात् तस्य शत इति शब्दात् पञ्चमी न भवति शतेन ऋणेन प्रयोजककर्त्रा शतम् इति प्रयोजककर्त्रा उत्तमर्णेन प्रयोज्यकर्त्रा प्रयोजककर्ता एकः प्रयोज्यकर्ता एकः प्रयोजककर्ता कः वर्तते शतं प्रयोज्यकर्ता कः उत्तमर्णः अत्र कर्म किं वर्तते अधमर्णः अतः प्रयोजककर्त्रा शतेन प्रयोज्यकर्त्रा उत्तमर्णेन अधमर्णः बन्धनं कारितः इति शतेन बन्धितः इति वाक्यस्य ण्यन्तस्य वाक्यस्य अयमर्थः
अत्र शतं ऋणं प्रयोजकत्वात् कर्तृसंज्ञं हेतुसंज्ञं च तदेव हेतुसंज्ञा अपि अस्ति किमर्थं तस्य प्रयोजकत्वात् प्रयोजकस्य पुनः कर्तृसंज्ञा अपि भवति इति अधीतमेव कथं तस्य कर्तृसंज्ञा कथं भवति इति अधीतं स्मरन्ति वा प्रयोजकस्य कर्तृसंज्ञा कथं भवति इति स्मरन्ति वा तत्प्रयोजको हेतुश्च तत्प्रयोजको हेतुश्च इत्यनेन कथं कर्तृसंज्ञा स्वतन्त्रः चकारबलेन चकारबलेन च इति उक्तत्वात् स्वतन्त्रः कर्ता इत्यस्मात् कर्ता इति पदस्य अनुवृत्तिः अत्रैव उक्तं वा अत्रैव अस्ति अग्रे एव अस्तु अत्र शतं ऋणं प्रयोजकत्वात् कर्तृसंज्ञं हेतुसंज्ञं च कथम् इति अग्रे एव वदति अहम् इदमेव न दृष्टं तत्प्रयोजको हेतुश्च इत्यत्र चकारेण कर्तृसंज्ञायाः अपि विधानात् चकारेण कर्तृसंज्ञायाः अपि विधानान् नाम इदं तस्मात् परं वर्तते अतः च इत्यनेन तस्य कर्तृ इत्यस्य अनुवृत्तिर्भवति तेन हेतुसंज्ञा अपि प्रयोजकस्य हेतुसंज्ञा कर्तृसंज्ञा च इति सिद्ध्यति अतः कर्तृसंज्ञायाः अपि विधानात् शतम् इत्यस्य प्रयोजकत्वं हेतुत्वं कर्तृसंज्ञा च ततश्च शतशब्दात् कर्तरि तृतीयां बाधित्वा अपवादत्वात् पञ्चमी स्यात् अतः अकर्तरि इत्युक्तम् शतशब्दात् कर्तरि तृतीयां बाधित्वा शतेन बन्धितः इत्यत्र शतशब्दात् कस्मिन् अर्थे तृतीया वर्तते शतशब्दात् कस्मिन् अर्थे तृतीया शतेन बन्धितः इति वाक्ये शत इत्यस्य कर्तृर्थे कथं कर्तरि कथं तृतीया कर्तृकरणयोस्तृतीया इत्यनेन अनुक्ते कर्तरि कर्तृकरणयोस्तृतीया इति तृतीया विभक्ति यतोहि अत्र शतम् इति कर्ता कर्ता केनापि प्रत्ययेन नोक्तः नाभिहितः अतः अनुक्तत्वात् कर्तुः तस्मिन् तृतीया विभक्तिः क्रियते शतशब्दात् कर्तरि तृतीया या प्राप्ता तां बाधित्वा अनेन पञ्चमी प्राप्नुयात् कदा अकर्तरि इति पदाभावे सूत्रे तदा पञ्चमी स्यात् किमर्थं विशेषविधानात् अपवादत्वात् अतः अकर्तरि इति उक्तम् इति भावः शतस्य हेतुत्वेपि कर्तृत्वात् न ततः पञ्चमी इति भावः शतस्य हेतुत्वं तु अस्ति परन्तु कर्तृत्वात् न ततः पञ्चमी शतेन बन्धितः इत्यत्र यद्यपि शतस्य हेतुत्वं वर्तते तथापि तस्य कर्तृसंज्ञा अस्ति इति हेतोः पञ्चमी न भवति अपि तु अनुक्ते कर्तरि तृतीया इति तृतीया विभक्तिरेव भवति इति एतावता इदमपि सूत्रं समाप्तं सर्वे अवगतवन्तो वा अनन्तरं विभाषागुणे स्त्रियाम् इति सूत्रम् अनेनापि पञ्चमी एव विभक्तिर्विधीयते हेतौ अर्थे कस्मात् अस्त्रीलिङ्गे विद्यमानः यः शब्दः गुणवाचकः तस्मात् हेतौ अर्थे पञ्चमी भवति कथं विकल्पेन गुणे हेतौ अस्त्रीलिङ्गे पञ्चमी वा स्यात् यः गुणवाचकः स्त्रीलिङ्गे अविद्यमानः तस्मात् हेत्वर्थे यदि स एव हेतुभूतः तस्मात् पञ्चमी विकल्पेन भवति पञ्चम्याः अभावे हेतौ तु तृतीया उक्ता एव अतः तृतीया अपि भवति उदाहरणं जाड्यात् बद्धः जाड्येन बद्धः जाड्यम् इति जडस्य गुणः वर्तते जाड्यम् अतः गुणवचनब्राह्मणादिभ्यः कर्मणि च इति जड इति शब्दात् श्यै प्रत्ययः कृतः श्यै इति तद्धितप्रत्ययः
कर्मणि भावे च भवति अयं शै प्रत्ययः अतः जडस्य भावः जाड्यम् अत्र गुणवाचकः अस्ति जड इति अतः तस्मात् शै प्रत्यये कृते जाड्य इति सम्पन्नः अयं च अस्त्रीलिङ्गः स्त्रीलिङ्गे नास्ति अयं नपुंसकलिङ्गे वर्तते हेतुश्च अस्ति बन्धनक्रियायां हेतुः वर्तते अतः तादृशात् जाड्य इति शब्दात् अनेन विकल्पेन पञ्चम्यां जाड्यात् बद्धः अभावे तृतीयायां जाड्येन बद्धः इति गुणे किं धनेन कुलं गुणवाचकादेव तृतीया इति किमर्थं यः गुणवाचकः एव नास्ति शब्दः तस्मात् गुणवाचकादेव पञ्चमी इति कुतः इति चेत् अगुणवाचकाः गुणभिन्नाः ये सन्ति तस्मात् पञ्चमी न स्यात् हेतौ तृतीया एव स्यात् उदाहरणार्थं धनेन कुलम् अत्र धनम् इति गुणः नास्ति अतः तस्मात् पञ्चमी न अपि तु हेतौ तृतीया एव अस्त्रियां किं बुद्ध्यामुक्तः बुद्धि इति स्त्रीलिङ्गे विद्यमानः स्त्रीलिङ्गे विद्यमाना तु पञ्चमी न भवति इति उक्तम् अतः मोचनक्रियायां यद्यपि बुद्धेः हेतुत्वम् अस्ति तथापि तस्मात् पञ्चमी न भवति कुतः स्त्रीलिङ्गे विद्यमानत्वात् अतः तस्मात् तृतीया एव तेन बुद्ध्या मुक्तः विभाषा इति योगविभागात् अगुणे स्त्रियां च क्वचित् धूमादग्निमान् नास्ति घटः अनुपलब्धेः अत्र कानिचन उदाहरणानि तादृशानि दृश्यन्ते यत्र गुणवाचकत्वमपि नास्ति तस्मात् पञ्चमी हेतौ एवं केचन स्त्रीलिङ्गे विद्यमानाः शब्दाः तस्मादपि हेतौ पञ्चमी क्वचित् दृश्यते कथं प्रामाणिकत्वेन कथं तत्र पञ्चमी साधनीया इति शङ्का तस्य समाधानत्वेन इदं वदति विभाषा इति योगविभागात् विभाषा इति योगः विभज्यते योगविभागः नाम सूत्रस्य विभागः क्रियते विभाषा गुणे स्त्रियाम् इति सम्पूर्णस्य सूत्रस्य द्विधा विभागः क्रियते विभाषा इति एकं पदं गुणे स्त्रियाम् इति एकं पदम् एतेन किं भवति विभाषा इति सूत्रस्य हेतौ पञ्चमी भवति इत्यर्थः सिद्ध्यति गुणे स्त्रियाम् इत्यस्य पुनः गुणवाचकात् स्त्रीलिङ्गे विद्यमानादपि हेतौ पञ्चमी भवति इति सिद्ध्यति अतः तेन किं केवलस्य विभाषा इति सूत्रस्य अर्थः भवति विकल्पेन हेतौ पञ्चमी सः गुणवाचको वा भवतु न भवतु एवं स्त्रीलिङ्गे विद्यमानः भवतु अथवा न अर्थात् अनेन स्त्रीलिङ्गे विद्यमानेभ्यः अपि किं भवति पञ्चमी भवति हेतौ गुणभिन्नेभ्यः अपि हेतौ पञ्चमी भवति एतद् उभयमपि सिद्ध्यति क्वचित् येषु प्रामाणिकेषु प्रयोगेषु पञ्चमी हेतौ दृश्यते तत्र कथं पञ्चमी साधनीया इति चेत् योगविभागेन अतः धूमात् अग्निमान् अत्र धूमः हेतुरेव परन्तु गुणः नास्ति तथापि अत्र पञ्चमी हेतौ दृश्यते अतः अत्र कथं पञ्चमी इति चेत् विभाषा इति योगविभागेन इति प्रतिपादयति तथा घटः नास्ति अनुपलब्धेः हेतोः घटः नास्ति इति वाक्यम् अनुपलब्धेः इति अनुपलब्धिः इति स्त्रियां विद्यमानः अयं स्त्रीलिङ्गवाचकः हेतुः अस्ति विभाषा इति योगविभागात् अत्र स्त्रीलिङ्गादपि पञ्चमी हेतौ सिद्धा इति बोधयति एतस्य व्याख्यां पुनः वयं सोमवासरे पठिष्यामः एतावदत्र समापयामः।